सर्वेभ्यो नमो नमः। मम नाम रचिता सिंह अस्ति। अहम एकादशी कक्षां पठामि। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया व्यक्तं पर्युपासते सदृढमचिन्त्यं च गूढश्चरन् ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतैः ते रताः। क्लेशोऽधिकरस्तेषाम् अव्यक्ता सत्यचेतसाम् अव्यक्ता हि गतिर्दुःखम्। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यानमुपासते। मृत्युसंसारसागरे